तुभ्यन्ता अङ्गिरस्तमास्यामतं काममग्ने। आशानां त्वा विश्वा आशाः। अनुनाद्यानुमतिरन्वितनुमते त्वम्। कामो भूतभूतस्य कामस्तदग्रे। ब्रह्मजज्ञानं पिता विराजा। यज्ञो रायो यज्ञः। आपो भद्रा आदित्पश्यामि। तुभ्यं भरन्ति यो देह्यः। पूर्वं देव अपरेण प्राणापानौ। हव्यवाहग्स्विष्टम्। देवेभ्यो वै स्वर्गो लोकस्थिरो भवत्। ते प्रजापतिमब्रुवन्। प्रजापते स्वर्गो वै नो लोकस्थिरो भूत्। तमन्विच्छेति। तं यज्ञक्रतुभिरन्वैच्छत्। तं यज्ञक्रतुभिर्नान्वविन्दत्। तमिष्टिभिरन्वैच्छत्। तमिष्टिभिरन्वविन्दत्। तदिष्टीनामिष्टित्वम्। येष्टयो ह वै नाम। ता इष्टयजित्याचक्षते परोक्षेण। परोक्षप्रिया इव हि देवाः। तमाशाब्रवीत्। प्रजापत आशया वैश्राम्यसि। अहमुवा आशास्मि। मान्नुयजस्व। अथ ते सत्यासा भविष्यति। अनस्वर्गं लोकं वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालं निरवपत्। आशायै चरुम्। अनुमत्यै चरुम्। ततो वै तस्य सत्याशा भवत्। अनस्वर्गं लोकमविन्दत्। सत्याह वा अस्याशा भवति। अनस्वर्गं लोकं विन्दति। य एतेन हविषा यजते। य उचैन देवं वेद। सोऽत्र जुहोति। अग्नये कामाय स्वाहाशायै स्वाहा। अनुमत्यै स्वाहा। प्रजापतये स्वाहा। स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तं कामो ब्रवीत्। प्रजापते कामेन वैश्राम्यसि। अहमु वै कामोऽस्मि। मान्नुयजस्व। अथ ते सत्यः कामो भविष्यति। अनस्वर्गं लोकं वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालं निरवपत्। कामाय चरुम्। अनुमत्यै चरुम्। ततो वै तस्य सत्यः कामो भवत्। अनस्वर्गं लोकमविन्दत्। सत्यो ह वा अस्य कामो भवति। अनस्वर्गं लोकं विन्दति। य एतेन हविषा यजते। य उचैन देवं वेद। सोऽत्र जुहोति। अग्नये कामाय स्वाहा। कामाय स्वाहा। अनुमत्यै स्वाहा। प्रजापतये स्वाहा। स्वर्गाय लोकाय स्वाहाग्नये स्वेष्टकृते स्वाहेति। तं ब्रह्मा ब्रवीत्। प्रजापते ब्रह्मणा वैश्राम्यसि। अहमु वै ब्रह्मास्मि। मान्नुयजस्व। अथ ते ब्रह्मन्वानि यज्ञो भविष्यति। अनस्वर्गं लोकं वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालं निरवपत्। ब्रह्मणे चरुम्। अनुमत्यै चरुम्। ततो वै तस्य ब्रह्मन्वानि यज्ञो भवत्। अनस्वर्गं लोकमविन्दत्। ब्रह्मन्वान् हवा अस्य यज्ञो भवति। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। य उचैन देवम् वेद सोऽत्र जुहोति। अग्नये कामाय स्वाहा ब्रह्मणे स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तै यज्ञो ब्रवीत्। प्रजापते यज्ञेन वैश्राम्यसि। अहमु वै यज्ञोऽस्मि मान्यजस्व। अथ ते सत्यो यज्ञो भविष्यति। अनुस्वर्गम् लोकम् वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालम् निरवपत्। यज्ञाय चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यो यज्ञोऽभवत्। अनुस्वर्गम् लोकमविन्दत्। सत्यो हवा अस्य यज्ञो भवति। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। य उचैन देवम् वेद सोऽत्र जुहोति। अग्नये कामाय स्वाहा यज्ञाय स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तमापो ब्रुवन्। प्रजापतेऽप्सु वै सर्वे कामाश्रिताः। वयमुवा आपस्मः। अस्मान्नु यजस्व। अथ त्वयि सर्वे कामाश्रयिष्यन्ते। अनुस्वर्गम् लोकम् वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालम् निरवपत्। अद्भ्यश्चरुम् अनुमत्यै चरुम्। ततो वै तस्मिन् सर्वे कामा अश्रयन्त। अनुस्वर्गम् लोकमविन्दत्। सर्वे हवा अस्मिन् कामा आश्रयन्ते। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। य उचैन देवम् वेद सोऽत्र जुहोति। अग्नये कामाय स्वाहाभ्यः स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तमग्निर्बलिमानब्रवीत्। प्रजापतेऽग्नये वै बलिमते सर्वाणि भूतानि बलिगुं हरन्ति। अहमु वा अग्निर्बलिमानस्मि मान्नुयजस्व। अथ ते सर्वाणि भूतानि बलिगुं हरिष्यन्ति। अनुस्वर्गम् लोकम् वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालम् निरवपत्। अग्नये बलिमते चरुम् अनुमत्यै चरुम्। ततो वै तस्मै सर्वाणि भूतानि बलिमहरन्। अनुस्वर्गम् लोकमविन्दत्। सर्वाणि हवा अस्मै भूतानि बलिगुं हरन्ति। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। य उचैन देवम् वेद सोऽत्र जुहोति। अग्नये कामाय स्वाहाग्नये बलिमते स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये स्वेष्टकृते स्वाहेति। तमनुवित्तिरब्रवीत्। प्रजापते स्वर्गम् वै लोकमनुविवित्ससि। अहमुवा अनुवित्तिरस्मि। मान्नुयजस्व। अथ ते सत्यानुवित्तिर्भविष्यति। अनुस्वर्गम् लोकम् वेत्स्यसीति। स एतमग्नये कामाय पुरोडाशमष्टाकपालम् निरवपत्। अनुवित्यै चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यानुवित्तिरभवत्। अनुस्वर्गम् लोकमविन्दत्। सत्या हवा अस्यानुवित्तिर्भवति। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। य उचैन देवम् वेद सोऽत्र जुहोति। अग्नये कामाय स्वाहानुवित्यै स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये त्वष्टकृते स्वाहेति। तावा एताः सप्त स्वर्गस्य लोकस्य द्वारः। दिवस्येन यो न वित्तयो नाम आशा प्रथमागुम् रक्षति। कामो द्वितीयाम् ब्रह्म तृतीयाम् यज्ञश्चतुर्थीम् आपः पञ्चमीम् अग्निर्बलिमान् षष्ठीम् अनुवित्तिः सप्तमीम् अनुहवे स्वर्गम् लोकम् विन्दति। कामचारोऽस्य स्वर्गे लोके भवति। एताभिरिष्टिभिर्यजते। यवुचैना एवम् वेद तास्वन्विष्टि पष्टौ हि वदान् दद्यात् कगुंसम् च स्त्रियै चाभारगुम् समृद्ध्यै। तपसा देवा देवतामग्र आयन् तपसर्षयः स्वर्वविन्दन् तपसा सपत्नान् प्रणुदामारातीः। येनेदम् विश्वम् परिभूतम् यदस्ति प्रथमजम् देवगम् हविषा विधेम। स्वयम्भुः ब्रह्म परमम् तपो यत् स एव पुत्रः स पिता स माता। तपोह यक्षम् प्रथमगम् सम्बभूव। श्रद्धया देवो देवत्वमश्नुते। श्रद्धा प्रतिष्ठा लोकस्य देवी। सा नो जुषाणोपयज्ञमागात्। कामवत्सामृतम् दुहाना। श्रद्धा देवी प्रथमजा ऋतस्य विश्वस्य भर्त्री जगतः प्रतिष्ठा। तागश्रद्धागुम् हविषा यजामहे। सा नो लोकममृतम् दधातु। ईशाना देवी भुवनस्याधिपत्नी। आगात् सत्यगम् हविरिदम् जुषाणम्। यस्माद्देवा जज्ञिरे भुवनम् च विश्वे तस्मै विधेम हविषा घृतेन। यथा देवैः सधमादम् मदेम। यस्य प्रतिष्ठोर्वन्तरिक्षम्। यस्माद्देवा जज्ञिरे भुवनम् च सर्वे तत्सत्यमर्चदुपयज्ञन्न आगात्। ब्रह्माहुतिरुपमोदमानम् मनसो वशे सर्वमिदम् बभूव। नान्यस्य मनो वशमन्विजाय। भीष्मो हि देवः सहसः सहीयान्। स नो जुषाण उपयज्ञमागात्। आगोतीनामधिपतिम् चेतसाम् च सङ्कल्पज्योतिम् देवम् विपश्चिम्। मनो राजानमिह वर्धयन्तः। उपहवेस्य सुमतौ स्याम। चरणम् पवित्रम् विततम् पुराणम्। येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः। अतिपाप्मानमरातिन्दरेम। लोकस्य द्वारमर्चिमत्पवित्रम् ज्योतिष्मद्भ्राजमानम् महस्वत्। अमृतस्य धारा बहुधा दोहमानम् चरणन्नो लोके सुधितान् दधातु। अग्निर्मूर्धा भुवः अनुनोद्यानुमतिरन्वितनुमते त्वम् अव्यवाहग्रस्विष्टम्। देवेभ्यो वै स्वर्गो लोकस्थिरो भवत्। ते प्रजापतिमब्रुवन् प्रजापते स्वर्गो वै नो लोकस्थिरो भूत्। तमन्विच्छेति तं यज्ञक्रतुभिरन्वैच्छत्। तं यज्ञक्रतुभिर्नान्वविन्दत्। तमिष्टिभिरन्वैच्छत्। तमिष्टिभिरन्वविन्दत्। तदिष्टीनामिष्टित्वम् येष्टयो ह वै नाम ता इष्टय इत्याचक्षते परोक्षेण। परोक्षप्रिया इव हि देवाः। तन्तपोऽब्रवीत् प्रजापते तपसा वैश्राम्यसि। अहमु वै तपोऽस्मि मान्नु यजस्व। अथ ते सत्यम् तपो भविष्यति। अनस्वर्गम् लोकम् वेत्स्यसीति। स एतमाग्नेयमष्टाकपालम् निरवपत्। तपसे चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यम् तपो भवत्। अनस्वर्गम् लोकमविन्दत्। सत्यगम् ह वा अस्य तपो भवति। अनुस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। यवुचैन देवम् वेद सोऽत्र जुहोति। अग्नये स्वाहा तपसे स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तद्गश्रद्धा ब्रवीत् प्रजापते श्रद्धया वैश्राम्यसि। अहमु वै श्रद्धास्मि मान्नु यजस्व। अथ ते सत्या श्रद्धा भविष्यति। अनस्वर्गम् लोकम् वेत्स्यसीति। स एतमाग्नेयमष्टाकपालम् निरवपत्। श्रद्धायै चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्या श्रद्धा भवत्। अनस्वर्गम् लोकमविन्दत्। सत्या ह वा अस्य श्रद्धा भवति। अनस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। यवुचैन देवम् वेद सोऽत्र जुहोति। अग्नये स्वाहा श्रद्धायै स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तगम् सत्यमब्रवीत् प्रजापते सत्येन वैश्राम्यसि। अहमु वै सत्यमस्मि मान्नु यजस्व। अथ ते सत्यगुम् सत्यम् भविष्यति। अनस्वर्गम् लोकम् वेत्स्यसीति। स एतमाग्नेयमष्टाकपालम् निरवपत्। सत्याय चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यगुम् सत्यमभवत्। अनस्वर्गम् लोकमविन्दत्। सत्यगम् ह वा अस्य सत्यम् भवति। अनस्वर्गम् लोकम् विन्दति। य एतेन हविषा यजते। यवुचैन देवम् वेद। सोऽत्र जुहोति। अग्नये स्वाहा सत्याय स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तं मनो ब्रवीत्। प्रजापते मनसा वैश्राम्यसि। अहमु वै मनोऽस्मि। मान्नुयजस्व। अथ ते सत्यं मनो भविष्यति। अनस्वर्गं लोकं वेत्स्यसीति। स एतमाग्नेयमष्टाकपालं निरवपत्। मनसे चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यं मनो भवत्। अनस्वर्गं लोकमविन्दते। सत्यगं हवा अस्य मनो भवति। अनस्वर्गं लोकं विन्दति। य एतेन हविषा यजते। यवुचैन देवं वेद। सोऽत्र जुहोति। अग्नये स्वाहा मनसे स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तञ्चरणमब्रवीत्। प्रजापते चरणेन वैश्राम्यसि। अहमु वै चरणमस्मि। मान्नुयजस्व। अथ ते सत्यं चरणं भविष्यति। अनस्वर्गं लोकं वेत्स्यसीति। स एतमाग्नेयमष्टाकपालं निरवपत्। चरणाय चरुम् अनुमत्यै चरुम्। ततो वै तस्य सत्यं चरणमभवत्। अनस्वर्गं लोकमविन्दत्। सत्यगुं हवा अस्य चरणं भवति। अनस्वर्गं लोकं विन्दति। य एतेन हविषा यजते। यवुचैन देवं वेद। सोऽत्र जुहोति। अग्नये स्वाहा चरणाय स्वाहा अनुमत्यै स्वाहा प्रजापतये स्वाहा स्वर्गाय लोकाय स्वाहाग्नये श्रेष्ठकृते स्वाहेति। तावायेताः पञ्च स्वर्गस्य लोकस्य द्वारः। अपाघा अनुवित्तयो नाम। तपः प्रथमागुं रक्षति। श्रद्धा द्वितीयाम् सत्यं तृतीयाम् मनश्चतुर्थीम् चरणं पञ्चमीम्। अनुहवै स्वर्गं लोकं विन्दति। कामचारोऽस्य स्वर्गे लोके भवति। य एताभिरिष्टिभिर्यजते। यवुचैना एवं वेद। तास्वन्विष्टि पष्ठौ हि वरान् दद्यात् कगुंसं च स्त्रियै च भारगं समृद्ध्यै। ब्रह्म वै चतुर्होतारः। चतुर्होतृभ्योऽधियज्ञो निर्मितः। नैनगुं सप्तम् नाभिचरितमागच्छति। य एवं वेद। यो ह वै चतुर्होतॄणां चतुर्होतृत्वं वेद। अथो पञ्चहोतृत्वम्। सर्वाः अस्मै दिशः कल्पन्ते। वाचस्पतिर्होता दशहोतॄणाम्। पृथिवी होता चतुर्होतॄणाम्। अग्निर्होता पञ्चहोतॄणाम्। वाग्होता षड्होतॄणाम्। महाहविर्होता सप्तहोतॄणाम्। एतद्वै चतुर्होतॄणाम् चतुर्होतृत्वम्। अथो पञ्चहोतृत्वम्। सर्वाः अस्मै दिशः कल्पन्ते। य एवं वेद एषा वै सर्वविद्या। एतद्भेषजम् एषा पङ्क्तिः स्वर्गस्य लोकस्याञ्जसाय निःसृतिः। एतानि योऽध्यैत्यचतिर्दर्शे यावत्तरसम् स्मरति अनवब्रवः सर्वमायुरेति विन्दते प्रजाम् रायस्पोषम् गौपत्यम् ब्रह्मवर्चसी भवति। एतानि योऽध्यैति स्पृणोत्यात्मानम् प्रजाम् पितॄन्। एतानि वा अरुण औपवेशिर्विदाञ्चकार एतैरधिवादमपाजयत्। अथो विश्वम् पाप्मानम् स्वर्ययौ। एतानि योऽध्यैति अधिवादम् जयति। अथो विश्वम् पाप्मानम् स्मरेति। एतैरग्निञ्चिन्वेत स्वर्गकामः एतैरायुष्कामः प्रजापशुकामो वा पुरस्ताद्दशहोतारमुदम् च मुपदधाति यावत्पदम् हृदयम् यजुषी पत्र्यौ च दक्षिणतः प्राञ्चम् चतुर्होतारम् पश्चादुदञ्चम् पञ्चहोतारम् उत्तरतः प्राञ्चगुं षड्होतारम् उपरिष्टात् प्राञ्चगुं सप्तहोतारम् हृदयम् यजोगुं क्षिपत्र्यश्च यथावकाशम् गृहान् यथावकाशम् प्रतिग्रहान् लोभम् वृणाश्च सर्वाहास्यैता देवता प्रीता अभेष्टा भवन्ति। सदैवमग्निम् चिनुते रथसंमितश्चेतव्यः वज्रो वै रथः वज्रेणैव पाप्मानम् भ्रातृम् जग्गस्तृणुते पक्षः संमितश्चेतव्यः एतावान् वै रथः यावत्पक्षः रथसंमितमेव चिनुते। इममेव लोकम् पशुबन्धेनाभिजयति। अथो अग्निष्टोमेन अन्तरिक्षमुख्येन स्वरति रात्रेण सर्वान् लोकानहीनेन अथो सत्रेण वरो दक्षिणा वरेणैव वरग्स्पृणोति। आत्मा हि वरः एकविगंसतिर्दक्षिणा ददाति। एकविगंसो वा इतः स्वर्गो लोकः प्रस्वर्गम् लोकमाप्नोति। असावादित्य एकविगंसः अमुमेवादित्यमाप्नोति। शतम् ददाति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिय प्रतितिष्ठति। सहस्रम् ददाति सहस्रसंमितः स्वर्गो लोकः स्वर्गस्य लोकस्याभिजित्यै अन्विष्टकम् दक्षिणा ददाति। सर्वाणि वयागुंसि सर्वस्याप्त्यै सर्वस्यावरुद्ध्यै यदि न विन्देत मन्थाने तावतो दद्यादोदनान् वा अश्नुते तम् कामम् यस्मै कामायाग्निश्चीयते। पष्ठौहीन् त्वन्तर्वतीम् दद्यात् सा हि सर्वाणि वयागंसि सर्वस्याप्त्यै सर्वस्यावरुद्ध्यै हिरण्यम् ददाति। हिरण्यज्योतिरेव स्वर्गम् लोकमेति वासो ददाति। तेनायुः प्रतिरते। वेदि तृतीये यजेत। त्रिषत्या हि देवाः स सत्यमग्निम् चिनुते। तदेतत्पशुबन्धे ब्राह्मणम् ब्रूयात्। नेतरेषु यज्ञेषु यो ह वै चतुर्होतॄननुसवनम् तर्पयितव्यान् वेद। तृप्यति प्रजया पशुभिः। उपैनगुम् सोमपीठो नमति। एते वै चतुर्होतारोऽनुसवनम् तर्पयितव्याः। ये ब्राह्मणा बहुविदः तेभ्यो यद्दक्षिणाननयेत्। दुरिष्टग् स्यात्। अग्निमस्य वृञ्जीरन्। तेभ्यो यथा श्रद्धम् दद्यात्। स्विष्टमेवैतत्क्रियते। नास्याग्निम् वृञ्जते। हिरण्येष्टको भवति। यावदुत्तममङ्गुलिकाण्डम् यज्ञपरुषा संमितम्। तेजो हिरण्यम्। यदि हिरण्यम् न विन्देत् शर्करा अक्ता उपदध्यात्। तेजो घृतम्। स तेजसमेवाग्निम् चिनुते। अग्निम् चित्वा सौत्रामन्यायजेत मैत्रावरुण्या वा वीर्येण वा एष व्यध्यते। योऽग्निम् चिनुते यावदेव वीर्यम् तदस्मिन् दधाति। ब्रह्मणः सायुज्यगुं स लोकतामाप्नोति। एतासामेव देवतानागुं सायुज्यम् साष्टितागुं समानलोकतामाप्नोति। य एतमग्निम् चिनुते यवुचैनमेवं वेद। एतदेव सावित्रे ब्राह्मणम्। अथो नाचिकेते यच्चामृतं यच्च मर्त्यम् यच्च प्राणिति यच्च न सर्वास्ता इष्टकाः कृत्वा उपकामतुघादधे। तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीत। सर्वास्त्रियः सर्वान् पुगुंसः सर्वन्न स्त्रीपुमञ्जयत्। सर्वास्ताः यावन्तः पागुंसवो भूमेः सङ्ख्याता देव मायया। सर्वास्ताः यावन्त ऊषाः पशूनाम् पृथिव्याम् पुष्टिर्हिताः। सर्वास्ताः यावतीः सिकताः सर्वाः अप्स्वन्तश्च याश्रिताः। सर्वास्ताः यावतीः शर्कराधृत्यै अस्याम् पृथिव्यामधि। सर्वास्ताः यावन्तोऽश्मानोऽस्याम् पृथिव्याम् प्रतिष्ठासु प्रतिष्ठिताः। सर्वास्ताः यावतीर्विरुधः सर्वाः विष्ठिताः पृथिवीमनो। सर्वास्ताः यावतीरोषधीः सर्वाः विष्ठिताः पृथिवीमनो। सर्वास्ताः यावन्तो वनस्पतयः अस्याम् पृथिव्यामधि। सर्वास्ताः यावन्तो ग्राम्याः पशवः सर्वे आरण्याश्च ये। सर्वास्ताः ये द्विपादश्चतुष्पादः अपाद उदरसर्पिणः। सर्वास्ताः यावदाञ्जनमुच्यते देवत्रा यच्च मानुषम्। सर्वास्ताः यावत्कृष्णाय सगुं सर्वम् देवत्रा यच्च मानुषम् सर्वास्ताः यावल्लोकाय सगुं सर्वम् देवत्रा यच्च मानुषम् सर्वास्ताः सर्वगुंसि सगुं सर्वं त्र्यपु देवत्रा यच्च मानुषम् सर्वास्ताः सर्वगुं हिरण्यगुं रजतम् देवत्रा यच्च मानुषम् सर्वास्ताः सर्वगुं सुवर्णगुं हरितम् देवत्रा यच्च मानुषम् सर्वास्ता इष्टकाः कृत्वा उपकामतु घादधे तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीद सर्वादिशो दिक्षु यच्चान्तर्भूतम् प्रतिष्ठितम् सर्वास्ता इष्टकाः कृत्वा उपकामतु घादधे तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीद अन्तरिक्षम् च केवलम् यच्चास्मिन्नन्तराहितम् सर्वास्ताः आन्तरिक्ष्यश्च याः प्रजाः गन्धर्वाप्सरसश्च ये सर्वास्ताः सर्वानुदारान् सलिलान् अन्तरिक्षे प्रतिष्ठितान् सर्वास्ताः सर्वानुदारान् सलिलान् स्थावराः प्रोष्याश्च ये सर्वास्ताः सर्वान् ध्वनिगुं सर्वान् ध्वगुंसान् हिमो यश्च शीयते सर्वास्ताः सर्वान् मरीचीन् विततान् नीहारो यच्च शीयते सर्वास्ताः सर्वा विद्युतः सर्वान् स्तनयित्नून् ह्रादुनीर्यच्च शीयते सर्वास्ताः सर्वाश्रवन्ते सरितः सर्वमप्सु चरम् च यत् सर्वास्ताः याश्च कोप्या याश्च नाद्याः समुद्रियाः याश्च वैशन्तीरुतः प्रासचीर्याः सर्वास्ताः ये चोत्तिष्ठन्ति जीमूताः याश्च वर्षन्ति वृष्टयः सर्वास्ताः तपस्तेज आकाशम् यच्चाकाशे प्रतिष्ठितम् सर्वास्ताः वायुम् वयागुंसि सर्वाणि अन्तरिक्षचरम् च यत् सर्वास्ताः अग्निगम् सूर्यम् चन्द्रम् मित्रम् वरुणम् भगम् सर्वास्ताः सत्यज्ञश्रद्धाम् तपोदमम् नाम रूपम् च भूतानाम् सर्वास्ता इष्टकाः कृत्वा उपकामदुघादधे तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीद सर्वान् दिवगुं सर्वान् देवान् दिवि यच्चान्तर्भूतम् प्रतिष्ठितम् सर्वास्ता इष्टकाः कृत्वा उपकामदुघादधे तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीद यावतीस्तारकाः सर्वाः। विततारोचने दिवि सर्वास्ताः ऋचो यजोगुंषि सामानि अथर्वाङ्गिरसश्च ये सर्वास्ताः इतिहासपुराणम् च सर्पदेवजनाश्च ये सर्वास्ताः ये च लोका ये चालोकाः अन्तर्भूतम् प्रतिष्ठितम् सर्वास्ताः यच्च ब्रह्म यश्च ब्रह्मा अन्तर्ब्रह्मम् प्रतिष्ठितम् सर्वास्ताः अहोरात्राणि सर्वाणि अर्धमासागश्च केवलान् सर्वास्ताः सर्वान् ऋतून् सर्वान् मासान् संवत्सरम् च केवलम् सर्वास्ताः सर्वम् भूतगुम् सर्वम् भव्यम् यच्चातोऽधिभविष्यति सर्वास्ता इष्टकाः कृत्वा उपगामतु घादधे तेन ऋषिणा तेन ब्रह्मणा तया देवतयाङ्गिरस्वध्रुवासीदा ऋचाम् प्राची महतीति गुच्यते दक्षिणामाहुर्यजुषामपाराम् अथर्वणामङ्गिरसाम् प्रतीची साम्नामुदीची महतीति गुच्यते ऋग्भ्यः पूर्वाह्ने दिवि देव ईयते यजुर्वेदे तिष्ठति मध्ये अह्ना सामवेदेनास्तमये महीयते वेदैरशोऽन्यस्त्रिभिरेति सूर्यः ऋग्भ्यो जातागुम् सर्वशो मूर्तिमागुः सर्वागतिर्याजुषी हैव शश्वत् सर्वम् तेजः सामरोप्यगम् शश्वत् सर्वगम् हेतम् ब्रह्मणा हैव सृष्टम् ऋग्भ्यो जातम् वैश्यम् वर्णमाहुः यजुर्वेदम् क्षत्रियस्याहुर्योनिम् सामवेदो ब्राह्मणानाम् प्रसूतिः पूर्वे पूर्वेभ्यो वच एतदूचुः आदर्शमग्निम् चिन्वानाः पूर्वे विश्वसृजोऽमृताः शतम् वर्षसहस्राणि दीक्षिताः सत्रमासत तप आसीत् गृहपतिः ब्रह्म ब्रह्माभवत् स्वयम् सत्यगुंहहोतैषामासीत् यद्विश्वसृज आसत अमृतमेभ्य उदगायत् सहस्रम् परिवत्सरान् भूतगुंह प्रस्तोतैषामासीत् भविष्यत्प्रतिचाहरत् प्राणो अध्वर्युरभवत् इदगुम् सर्वगुम् शिशासताम् अपानो विद्वानामृतः प्रतिप्रातिष्ठतध्वरे आर्तवा उपगातारः सदस्या ऋतवो भवन् अर्धमासाश्च मासाश्च चमसाध्वर्यवो भवन् असगुम् सद्ब्रह्मणस्तेजः अच्छावाको भवद्यशः ऋतमेषाम् प्रशास्तासीत् यद्विश्वसृज आसत ऊर्ग्राजानमुदवहत् ध्रुवगोपः सहोऽभवत्। ओजोभ्यष्टौ ग्राविन्नः। यद्विश्वसृज आसत अपचितिः पोत्रीयामयजत् नेष्ट्रीयामयजत्विषिः। आग्नेऽध्राद्विदुषी सत्यम् श्रद्धा हैवायजत्स्वयम्। इरापत्नी विश्वसृजा आगोतिरपि नड्ढविः। इध्मगुं हक्षुच्चैभ्य उग्रे तृष्णा चावहतामुभे। वागेडागं स्वब्रह्मण्यासीत् छन्दो योगान् विजानति। कल्पतन्त्राणि तन्वानाहः सग्रस्थाश्च सर्वशः। अहोरात्रे पशुपाल्यौ मुहूर्ताः प्रेष्या अभवन्। मृत्युस्ततभवद्धाता शमितोऽग्रो विशाम्पतिः। विश्वसृजः प्रथमाः सत्रमासत सहस्रदमम् प्रसुतेन यन्तः। ततो हजज्ञे भुवनस्य गोपाः हिरण्मयः शकुनिर्ब्रह्मणाम। येन सूर्यस्तपति तेजसेद्धः पिता पुत्रेण पितृमाणि योनियोनौ। नावेदविन्मनुते तम् बृहन्तम् सर्वानुभमात्मानगुम् सम्पराय। एष नित्यो महिमा ब्राह्मणस्य न कर्मणा वर्धते नो कनीयान्। तस्यैवात्मा पदवित्तम् विदित्वा न कर्मणा लिप्यते पापकेन। 55 संवत्सराः 55 15 55 17 55 21। विश्वसृजागम् सहस्रसंवत्सरम्। एतेन वै विश्वसृज इदम् विश्वमसृजन्त। यद्विश्वमसृजन्त तस्माद्विश्वसृजः विश्वमेनाननु प्रजायते। ब्रह्मणः सायुज्यगुं सलोकतायन्ति। एतासामेव देवतानागुं सायुज्यम् साष्टितागुं समानलोकतायन्ति। य एतदुपयन्ति ये चैनत्प्राहुः येभ्यश्चैनत्प्राहुः। ॐ हरिः।